মই এষ্ট্ৰগুৰু ৰেখাই লৈ আহিছোঁ এটা মন্ত্ৰ, যি মন্ত্ৰ শুনিলে বা জপ কৰিলে অবিবাহিতৰ বিবাহত হোৱা বিলম্ব আৰু বিবাহত হোৱা যিকোনো বাধা আঁতৰি যায়। এই মন্ত্ৰ ভগৱান শিৱ আৰু দেৱী পাৰ্বতীক সমৰ্পিত কৰা হৈছে। এই মন্ত্ৰৰ অৰ্থ হ'ল, হে গৌৰী, শংকৰৰ অৰ্ধাংগিনী, আপুনি যেনেদৰে প্ৰভু শংকৰৰ প্ৰিয়, তেনেদৰে হে কল্যাণ কৰতা মা, মোকো এজন দুৰ্লভ পতি প্ৰদান কৰক। এই মন্ত্ৰ ৰাতিপুৱা গা পা ধুই শুদ্ধভাৱে অতি বিশ্বাসেৰে শিৱ পাৰ্বতীৰ ফটো অথবা মূৰ্তি আগত ৰাখি ফুল বেলপাত দি পূজা কৰিব আৰু শুদ্ধভাৱে এই মন্ত্ৰ 108 বাৰ জপ কৰিব। অথবা যদিহে আপোনালোকৰ ভুল হোৱাৰ সম্ভাৱনা থাকে, তেনেহ'লে এই মন্ত্ৰ 108 বাৰ শুনিব। সদায় নোৱাৰিলেও যদিহে আপোনালোকে অন্ততঃ সোমবাৰে এই মন্ত্ৰ 108 বাৰ শুনে, তেতিয়াও আপোনালোকৰ এই মন্ত্ৰই আপোনালোকৰ বিবাহত থকা বাধা বিঘিনিবোৰ দূৰ কৰিব বুলি বিশ্বাস কৰা হয়। शंकरार्धांगी यथा तुम शंकर प्रिया तथा मां गुरु कल्याणी कांत कांतां सुदुर्लभा। हे गौरी शंकरार्धांगी यथा तुम शंकर प्रिया तथा मां गुरु कल्याणी कांत कांतां सुदुर्लभा। हे गौरी शंकरार्धांगी यथा तुम शंकर प्रिया तथा मां गुरु कल्याणी कांत कांतां सुदुर्लभा। हे गौरी शंकरार्धांगी यथा तुम शंकर प्रिया तथा मां गुरु कल्याणी कांत कांतां सुदुर्लभा। हे गौरी शंकरार्धांगी यथा तुम शंकर प्रिया तथा मां गुरु कल्याणी कांत कांतां सुदुर्लभा। हे गौरी शंकरार्धांगी यथा तुम शंकर प्रिया तथा मां गुरु कल्याणी कांत कांतां सुदुर्लभा। हे गौरी शंकरार्धांगी यथा तुम शंकर प्रिया तथा मां गुरु कल्याणी कांत कांतां सुदुर्लभा। हे गौरी शंकरार्धांगी यथा तुम शंकर प्रिया तथा मां गुरु कल्याणी कांत कांतां सुदुर्लभा। हे गौरी शंकरार्धांगी यथा तुम शंकर प्रिया तथा मां गुरु कल्याणी कांत कांतां सुदुर्लभा। हे गौरी शंकरार्धांगी यथा तुम शंकर प्रिया तथा मां गुरु कल्याणी कांत कांतां सुदुर्लभा। हे गौरी शंकरार्धांगी यथा तुम शंकर प्रिया तथा मां गुरु कल्याणी कांत कांतां सुदुर्लभा। हे गौरी शंकरार्धांगी यथा तुम शंकर प्रिया तथा मां गुरु कल्याणी कांत कांतां सुदुर्लभा। हे गौरी शंकरार्धांगी यथा तुम शंकर प्रिया तथा मां गुरु कल्याणी कांत कांतां सुदुर्लभा। हे गौरी शंकरार्धांगी यथा तुम शंकर प्रिया तथा मां गुरु कल्याणी कांत कांतां सुदुर्लभा। हे गौरी शंकरार्धांगी यथा तुम शंकर प्रिया तथा मां गुरु कल्याणी कांत कांतां सुदुर्लभा। हे गौरी शंकरार्धांगी यथा तुम शंकर प्रिया तथा मां गुरु कल्याणी कांत कांतां सुदुर्लभा। हे गौरी शंकरार्धांगी यथा तुम शंकर प्रिया तथा मां गुरु कल्याणी कांत कांतां सुदुर्लभा। हे गौरी शंकरार्धांगी यथा तुम शंकर प्रिया तथा मां गुरु कल्याणी कांत कांतां सुदुर्लभा। हे गौरी शंकरार्धांगी यथा तुम शंकर प्रिया तथा मां गुरु कल्याणी कांत कांतां सुदुर्लभा।
शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम् हे गौरी
शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम् हे गौरी
शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम् हे
हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम् हे गौरी शङ्करार्धाङ्गी